नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डं प्रक्षिप्तः सर्गः। इन्द्रद्वारा सीतायै दिव्यपायसदानं। प्रवेशितायां सीतायां लङ्कां प्रति पितामहः तदा प्रोवाच देवेन्द्रं परितुष्टं शतक्रतुं त्रैलोक्यस्य हितार्थाय रक्षसामहिताय च लङ्कां प्रवेशिता सीता रावणेन दुरात्मना। पतिव्रता महाभागा नित्यं चैव सुखैदिता अपश्यन्ती च भर्तारं पश्यन्ती राक्षसी जनं राक्षसीभिः परिवृता भर्तृदर्शनलालसा निविष्टा हि पुरी लङ्का तीरे नदनदीपतेः। कथं यास्यति तां रामः तत्रस्तां तामनिन्दितां दुःखं संचिन्तयन्ती सा बहुशः परिदुर्लभां प्राणयात्रामकुर्वाणा प्राणां त्यक्ष्यत्य संशयं सबूय संशयो जातः सीताया प्राणसंक्षये। सत्वं शीघ्रमितो गत्वा सीतां पश्य शुभाननां प्रविश्य नगरीं लङ्कां प्रयच्छ हविरुत्तमम्। एवमुक्तो देवेन्द्रः पुरीं रावणपालिताम् आगच्छन्निद्रया सार्धं भगवान् पागशासनः। निद्रां चोवाच गच्छत्वं राक्षसान् सम्प्रमोहय। सा तदोक्ता मघवता देवी परमहर्षिता देवकार्यार्थसिद्ध्यर्थं प्रामोहयद राक्षसान्। एतस्मिन्नन्तरे देवः सहस्राक्षः शशीपतिः आससाद वनस्तां तां वचनं चेदमब्रवीत्। देवराजोऽस्मि भद्रं ते इह चास्मि शुचिस्मिते अहं त्वां कार्यसिद्ध्यर्थं राघवस्य महात्मनः साहाय्यं कल्पयिष्यामि मा शुचो जनकात्मजे। मत्प्रसादात् समुद्रं स तरिष्यति बलैः सह मयैवेह च राक्षस्यः मायया मोहिता शुभे। तस्मादन्नमिदं सीते कविष्यान्नमहं स्वयं सत्वां संगृह्य वैदेही आगतः सह निद्रया। एतत्क्ष्यति मत्तस्तान् नत्वां बाधिष्यते शुभे क्षुतादृशा च रम्भोरुवर्षाणामयुतैरपि। एवमुक्ता तु देवेन्द्रम् उवाच परिशङ्किता कथं जानामि देवेन्द्रं त्वामिहस्तं शशीपतिं देवलिङ्गानि दृष्टानि रामलक्ष्मणसन्निधौ तानि दर्शय देवेन्द्र यदि त्वं देवराट् स्वयं। सीताया वचनं श्रुत्वा तथा चक्रे शशीपतिः पृथिवीं नास्पृशत् पद्भ्याम् अनिमेषे क्षणानि च। अरजोऽम्बरधारी च नम्लानकुसुमस्तथा तं ज्ञात्वा लक्षणैः सीता वासवं परिहर्षिता। उवाच वाक्यं रुदति भगवन् राघवं प्रति सह भ्रात्रा महाबाहुः दिष्ट्या मे श्रुतिमागतः। यथा मे श्वशुरो राजा यथा च मिथिलाधिपः तथा त्वामद्य पश्यामि सनादो मे पतिस्त्वया। तवाज्ञया च देवेन्द्र पयोभूतमितं हविः अशिष्यामि त्वया दत्तं रघूणां कुलवर्धनम्। इन्द्रहस्तात् गृहीत्वा तत् पायसं सा शुचिस्मिता न्यवेदयद भद्रे सा लक्ष्मणाय च मैथिली। यदि जीवति मे भर्ता सह भ्रात्रा महाबलः इदमस्तु तयोर्भक्त्या तदा स्नात् पायसं स्वयम्। इतीव तत्प्राश्य हविर्वरानना जगोक्षुधा दुःखसमुद्भवं च तम् इन्द्रात् प्रवृत्तिमुपलभ्य जानकी काकुस्तयो प्रीतमना बभूव।
स चाभिषक्रस्त्रिदिवालयं तदा प्रीतो ययौ राघवकार्यसिद्धये आमन्त्य सीतां स ततो महात्मा जगामनिद्रासहितस्वमालयम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे इन्द्रद्वारा सीतायै दिव्यपायसदानं नाम प्रक्षिप्तः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।